नमस्ते सुन्दरी माधवी माधवि चन्द्रसहोदरि ए ममये मुनिगणवन्दितमोक्षप्रदायिनि मञ्जुलबाषिणि वेदनुते पङ्कजवासिनि देवसुपूजित सद्गुणवर्षि शान्तियुते जय जय हे मधुसूदनकामिनि आदिलक्ष्मि परिपालय जय जय हे मधुसूदनकामिनि आदिलक्ष्मी परिपालय मा हैकलिकल्मशनाशिनि कामिनि वैदिकरूपिणि वेदमये क्षीरसमुद्भवमङ्गलरूपिणि मन्त्रनिवासिनि मन्त्रनु मङ्गलदायिनि अम्बुजवासिनि देवगणाश्रितपादयुते जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि सदपालय माम् जय जय हे मधुसूदनकामिनि धान्यलक्ष्मि सदपालय मां जय वरवर्षिणि वैष्णविभार्गविमन्त्रस्वरूपिणि मन्त्रमये सुरगणपूजितशीघ्र पल प्रदज्ञानविकासिनि शास्त्रनुते भवभयहारिणि पापविमोचनि साधुजनाश्रितपादयुते जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि परिपालय माम् जय जय हे मधुसूदनकामिनि धैर्यलक्ष्मि परिपालय मां जय जय दुर्गतिनाशिनि कामिनि सर्वफलप्रदशास्त्रमये हृदगजतुरगपदातिसमावृतपरिजनमण्डितलोकनुते हरिहरब्रह्मसुपूजितसेविततापनिवारिणिपादयुते जय जय हेम दनकामिनि गजलक्ष्मीरूपेण पालय माम् ऐकगवाहिनि मोहिनि चक्रिणि राघविवर्दिनि ज्ञानमये गुणगणवारदि लोक इतैषिणि स्वरसप्तभूषितगाननुते सकलसुरासुरदेवमुनीश्वर मानवन्दितपादयुते जय जय हे मधुसूदनकामिनि सन्तानलक्ष्मि त्वं पालय मा जयकमलासिनि सद्गतिदायिनि ध्यानविकासिनि गानमये अनुदिनमर्जितकुङ्कुमदुसरभूषितवासितवाद्यनुते कनकदरास्तुति वैभवन्दितशङ्करदेशिकमान्यपदे जय जय हे मधुसूदनकामिनि विजयलक्ष्मि सदपालय माम् जय जय हे मधुसूदनकामिनि विजयलक्ष्मी सदपालय मां विजयलक्ष्मी सदपालय मा प्रणतसुरेश्वरी भारती भार्गविशोकविनाशिनिरत्नमये मणिमयभूषितकर्णविभूषण शान्तिसमावृत नवनिदिदाहिनि कलिमलहारिणि कामितपलप्रद अस्तयुते जय जय हे मधुसूदनकामिनिवेद्यालक्ष्मी सदपालय माम् जय जय हे मधुसूदनकामिनि विद्यालक्ष्मी सदपालय माम् मि <Dhimi>, Guma दिमि Guma दिमि Guma दिमिधुन्दुविनादसुपूर्णमये गुम गुम गुं गुम गुं गुम गुं गुम शङ्कनिनादसुवाद्यनुते जय जय हे मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय मां जय जय हे मधुसूदनकामिनि धनलक्ष्मीरूपेण पालय माम् अष्टलक्ष्मि नमस्तुभ्यं वरदे कामरूपिणि विष्णुवक्षः स्थलारूढे भक्तमोक्षप्रधायिनि अष्टलक्ष्मि नमस्तुभ्यं वरदे कामरूपिणि विष्णुवक्षस्थलारूढे भक्तमोक्षप्रधायिनि शङ्खचक्रगदाहस्ते विश्वरूपिणि ते जयः जगन्मात्रे ಸ್ನೇಹಿತರೆ ಈ ವಿಡಿಯೋ ಇಷ್ಟವಾದಲ್ಲಿ ಲೈಕ್ ಶೇರ್ ಆ್ಯಂಡ್ ಕಾಮೆಂಟ್ ಮಾಡಿ ಮುಂದಿನ ವೀಡಿಯೋಸ್ಗಳಿಗಾಗಿ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಧನ್ಯವಾದಗಳು